श्री हनुमत्कवचम् श्रीमदानन्दरामायणान्तर्गत श्री हनुमत्कवचम्। ओम श्री हनुमते नमः। ओम अस्य श्री हनुमत्कवच स्तोत्र महामन्त्रस्य श्रीरामचन्द्र ऋषिः श्री हनुमान परमात्मा देवता अनुष्टुप् छन्दाः मारुतात्मजेति बीजम् अंजनी सूनुरीति शक्तिः लक्ष्मण प्राणदातेति कीलकम् रामदूतायेतीति अस्त्रम् हनुमान देवता इति कवचम् पिङ्गाक्षोमित विक्रम इति मन्त्राः श्रीरामचन्द्र प्रेरणया रामचन्द्र प्रीत्यर्थम् मम सकल कामना सिद्ध्यर्थम् जपे विनियोगाः अथ करन्यासः। ओम रां अंजनी सुताय अंगुष्ठाभ्याम् नमः। ओम ह्रीं रुद्रमूर्तये तर्जनीभ्याम् नमः। ओम रों रामदूताय मध्यमाभ्याम् नमः। ओम ह्रीं वायुपुत्राय अनामिकाभ्याम् नमः। ओम रों अग्निगर्भाय कनिष्ठिकाभ्याम् नमः। ओम रः ब्रह्मास्त्र निवारणाय करतल करपृष्ठाभ्याम् नमः। अथाङ्गन्यासः। ओम रां अंजनीसुताय हृदयाय नमः। ओम ह्रीं रुद्रमूर्तये शिरसे स्वाहा। ओम रों रामदूताय शिखायै वसट। ओम ह्रीं वायुपुत्राय कवचाय हुं। ओम रौं अग्निगर्भाय नेत्रत्रयाय वषट। ओम रः ब्रह्मास्त्र निवारणाय अस्त्राय फट। भूर्भुवः स्वरोमीति दिग्बन्धः। अथ ध्यानम् ध्यायेत् बालदिवाकरद्युतिनिभम् देवारिदर्पापहम् देवेन्द्र प्रमुखम् प्रशस्तयशसम् देदीप्यमानम् रुचा सुग्रीवादि समस्त वानरयुतम् सुव्यक्ततत्त्वप्रियम् संसक्तारुणलोचनम् पवनजम् पीताम्बरालङ्कृतम् उद्यान्मार्तण्डकोटिप्रकटरुचियुतम् चारुवीरासनस्थम् मौञ्जे यज्ञोपवीताभरणरुचिशिखम् शोभितम् कुण्डलाङ्गम् भक्तानामीष्टदम् तम् प्रणतमुनिजनम् वेदनाद प्रमोदम् ध्याये देवम् विधेयम् प्लवगकुलपतिम् गोष्पदीभूतवार्धिम् वज्राङ्गम् पिङ्गकेशाढ्यम् स्वर्णकुण्डलमण्डितम् निगूढमुपसङ्गम्य पारावारपराक्रमम् स्फटिकाभम् स्वर्णकान्तिम् द्विभुजम् च कृताञ्जलिम् कुण्डलद्वय संशोभितमुखाम्भोजम् हरिम् भजे। सव्यहस्ते गदायुक्तम् वामहस्ते कमण्डलम् उद्यद्दक्षिणदोर्दण्डम् हनुमन्तम् विचिन्तयेत्। अथ मन्त्रः। ओम नमो हनुमते शोभिताननाय यशोलङ्कृताय अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकाय कपिसैन्यप्रकाशन पर्वतोत्पाटनाय सुग्रीवसहायकरण परोच्चारण कुमार ब्रह्मचर्य गम्भीर शब्दोदय। ओम ह्रीं सर्वदुष्टग्रह निवारणाय स्वाहा। ओम नमो हनुमते एहि सर्वग्रह भूतानां शाकिनी डाकिनीनां विषमदुष्टानां सर्वेषामाकर्षयाकर्षय मार्दय मार्दय छेदय छेदय मर्त्यान् मारय मारय शोषय शोषय प्रज्वल प्रज्वल भूतमण्डल पिशाच मण्डल निरसनाय भूतज्वर प्रेतज्वर चातुर्थिक ज्वर ब्रह्म राक्षस पिशाच छेदनः प्रिया विष्णुज्वर महेश ज्वर छिन्दी छिन्दी भिन्दी भिन्दी अक्षिशूले शिरोभ्यन्तरे अक्षिशूले गुल्मशूले चित्तशूले ब्रह्म राक्षस कुल प्रबल नागकुल विष निर्विष झटिति झटिति। ओम ह्रीं फट घेके स्वाहा। ओम नमो हनुमते पवनपुत्र वैश्वानरमुख पाप दृष्टि शोधा दृष्टि हनुमते
भो अद्यापुरे स्वाहा स्वगृहे द्वारे पट्टके तिष्ठ तिष्ठेति तत्र रोगभयं राजकुलभयं नास्ति तस्योच्चारणमात्रेण सर्वे ज्वरा नश्यन्ति। ॐ ह्रां ह्रीं ह्रूं फट् घे घे स्वाहा। श्रीरामचन्द्र उवाच हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः अधस्तु विष्णुभक्तस्तु पातु मध्यं च पावनीः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरम् सुग्रीवः सचिवः पातु मस्तकं वायुनन्दनाः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरम् नेत्रे छायापहारी च पातु नः बलवगेश्वराः कपोले कर्णमूले च पातु श्रीरामकिङ्कराः नासाग्रम् अञ्जनीसूनुः पातु वक्त्रम् हरीश्वराः वाचं रुद्रप्रियः पातु जिह्वाम् पिङ्गललोचनाः पातु देवः फाल्गुनेष्टः चिबुकम् दैत्यदर्पः पातु कण्ठम् च दैत्यारिः स्कन्धौ पातु सुरार्चिताः भुजौ पातु महातेजः करौ च चरणायुधाः नगरन्नखायुधः पातु कुक्षौ पातु कपीश्वराः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधाः लङ्कानिभञ्जनः पातु पृष्ठदेशे निरन्तरम् नाभिम् च रामदूतस्तु कटिम् पात्वनिलात्मजः गुह्यम् पातु महाप्राज्ञो लिङ्गम् पातु शिवप्रियाः ऊरू च जानुनी पातु लङ्का प्रसादभञ्जनाः जङ्गे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलाः अचलोद्धारकः पातु पादौ भास्करसन्निभाः अङ्गान्यामितसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा सर्वाङ्गानि महाशूरः पातु रोमाणि चात्मवेत् हनुमत्कवचम् यस्तु पठेद् विद्वान् विचक्षणाः स एव पुरुषः श्रेष्ठो मुक्तिम् च विन्दति त्रिकालमेककालम् वा पठेन्मासत्रयम्